वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः सर्वदैवैकशरणन् सर्वदेवैकदैवतम् समस्तदेवा कवचन् सर्वदेवा शिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते राजद्वारे पठेद्धोरे संग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यादिष्टतमं लोके तत्तत् प्राप्नोत्या संशयः ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्ड पुराणे ब्रह्मानाद संवादे श्री वेङ्कटगिरि माहात्म्ये श्री वेङ्कटेश स्तोत्रम् वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः सर्वदैवैकशरणन् सर्वदेवैकदैवतम् समस्तदेवा कवचन् सर्वदेवा शिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते राजद्वारे पठेद्धोरे संग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्
रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यादिष्टतमं लोके तत्तत्प्राप्नोत्या संशयः ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारसंवादे श्रीवेङ्कटगिरिमाहात्म्ये श्रीवेङ्कटेशस्तोत्रम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः सर्वदैवैकशरणं सर्वदेवैकदैवतं समस्तदेवाकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते। राजद्वारे पठेद्धोरे संग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यादिष्टतमं लोके तत्तत्प्राप्नोत्या संशयः ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारसंवादे श्रीवेङ्कटगिरिमाहात्म्ये श्रीवेङ्कटेशस्तोत्रम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः
श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः सर्वदैवैकशरणन् सर्वदेवैकदैवतम् समस्तदेवा कवचन् सर्वदेवा शिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते राजद्वारे पठेद्धोरे संग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यादिष्टतमं लोके तत्तत् प्राप्नोत्या संशयः ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्ड पुराणे ब्रह्मानाद संवादे श्री वेङ्कटगिरि माहात्म्ये श्री वेङ्कटेश स्तोत्रम् वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः सर्वदैवैकशरणन् सर्वदेवैकदैवतम् समस्तदेवा कवचन् सर्वदेवा शिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते राजद्वारे पठेद्धोरे संग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यादिष्टतमं लोके तत्तत् प्राप्नोत्या संशयः ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते
कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं ब्रह्माण्डे नास्ति किञ्चन, वेङ्कटेशसमो देवो न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे श्रीवेङ्कटगिरिमाहात्म्ये श्रीवेङ्कटेशस्तोत्रम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज। श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः। रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः। सर्वदैवैकशरणं सर्वदेवैकदैवतं समस्तदेवा कवचं सर्वदेवाशिखामणिः। इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते। राजद्वारे पठेद्धोरे सङ्ग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम्। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यादिष्टतमं लोके तत्तत् प्राप्नोत्या संशयः। ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः। विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम्। मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं ब्रह्माण्डे नास्ति किञ्चन, वेङ्कटेशसमो देवो न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे श्रीवेङ्कटगिरिमाहात्म्ये श्रीवेङ्कटेशस्तोत्रम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज। श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः। रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनितिः सर्वभूतानां भयकृद्भयानाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावासः श्रीनिवासः श्रियापतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटानायकः।
सर्वदैवैकशरणन् सर्वदेवैकदैवतम् समस्तदेवा कवचन् सर्वदेवा शिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिता तेजसः त्रिकाले यः पठेन्नितन्व्यं पापं तस्य न विद्यते राजद्वारे पठेद्धोरे संग्रामे रिपुसङ्कटे भूता सर्पा पिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यादिष्टतमं लोके तत्तत् प्राप्नोत्या संशयः ईश्वरयन् राजसन्मानं भक्तिमुक्तिफलप्रदमः विष्णोर्लोकैकसोपानं सर्वदुःखैजकनाशनं सर्वैश्वर्यप्रदं यत्तः सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनाद संवादे श्रीवेङ्कटगिरिमाहात्म्ये श्रीवेङ्कटेश स्तोत्रम्।